नमस्कारः सुप्रभातम्। अद्यतनी वार्ताः। ओडिशा नगरे प्रथम चरणस्य मतदानस्य नामाङ्कनं गुरुवासरे समाप्तं भवति स्म। ओडिशा नगरे प्रथम चरणस्य मतदानस्य नामाङ्कनपत्राणां पञ्जीकरणस्य अन्तिमतिथिः 25 एप्रिल गुरुवासरः आसीत्। चतुर्णां लोकसभा आसनानां 28 विधानसभा आसनानां च प्रथम चरणस्य मतदानस्य नामाङ्कन प्रक्रिया अधिसूचनायाः आधारेण 24+200 तमस्य वर्षस्य अप्रिल मासस्य 18 दिनाङ्के ओडिशा नगरे आरब्धा आसीत्। ज्ञातव्यं यत् अधिसूचनायाम् उक्तं यत् अभ्यर्थिनः 25 एप्रिल 24+200 पर्यन्तं नामाङ्कनपत्रं दातुं शक्नुवन्ति। जेईई मुख्यपरीक्षायाः परिणामः आगतः अस्ति। राष्ट्रीय परीक्षण संस्थायाः अभियान्त्रिक प्रवेशार्थं जेईई मुख्यपरीक्षायाः परिणामान् बुधवासरे प्रकाशितवान्। 56 अभ्यर्थिनः 100% अंकं प्राप्तवन्तः। 100% सूचौ ओडिशा प्रदेशस्य कोऽपि छात्रः नास्ति। अधिकांश तेलंगाना देशस्य इति कथ्यते। परीक्षायाः द्वितीय संस्करणस्य कृते 10 लक्षाधिकाः अभ्यर्थिनः उपस्थिताः आसन्। भ्रष्टाचारे संलग्नः मुख्य अध्यापकः निलम्बितः अभवत्। अध्यापनस्य स्थाने मुख्य अध्यापकः भ्रष्टाचारे प्रवृत्तः। बालकान् नैतिकतां पाठयितुं स्थाने सः स्वयं नैतिकतां विस्मृतवान्। सर्वदा अन्यधनं हर्तुम् आरब्धवान्। अन्ते च निलम्बितम्। एतादृशः एकः प्राचार्यः मयूरभञ्जमण्डलस्य जशीपुर खण्डस्य सनानी उच्चविद्यालयस्य प्राचार्यः सुनाराम माराण्डी अस्ति। संयुक्त राष्ट्रसंघे अमेरिका रूसयोः सम्मुखीनम् अभवत्। रूस देशः पुनः एकवारं विवादं प्राप्नोति। कतिपय दिनानि पूर्वं गणमाध्यम प्रतिवेदनपत्रे उक्तं यत् रूस देशः पृथिव्याः कक्षायां परमाणुशस्त्रं स्थापयितुं योजना कुर्वन् अस्ति। रूस देशेन एतां सूचनां सर्वथा नाङ्गीकृतं, परन्तु संयुक्त राष्ट्रसङ्घस्य सुरक्षापरिषदे पृथिव्याः कक्षायां परमाणुशस्त्राणि न स्थापयितुम् अमेरिकादेशेन प्रस्तावः कृतः। ततः परं सत्यं प्रकाशितम्। अनंत अंबानी इत्यस्य विवाहः भारते एव भविष्यति। सम्प्रति उद्योगपतीनां विवाहः स्वदेशे एव भवति। देशस्य सुप्रसिद्ध व्यापारिणः मुकेश अंबानी इत्यस्य पुत्रस्य अनंत अंबानी इत्यस्य विवाहस्य प्रतीक्षा सर्वे उत्सुकतापूर्वकं कुर्वन्ति। गुजरातस्य जामनगरे अनुराधकयोः पूर्वविवाहस्य 3 दिवसाः अनन्तरम् अधुना तयोः विवाहः जुलाई मासस्य 12 दिनाङ्के भविष्यति। जसर नगरे पारिवारिक विवाहस्य सज्जता प्रचलति। अमेरिका देशः गुप्तरूपेण क्षेपणास्त्राणि यूक्रेन देशं प्रेषितवान्। अमेरिका देशः यूक्रेन देशस्य रूस देशेन सह युद्धं निरन्तरं कर्तुं साहाय्यं कुर्वन् आसीत्। व्हाइट हाउस यूक्रेन देशं निरन्तरं सैन्यसाहाय्येन रूस विरुद्धं युद्धं कर्तुं प्रोत्साहयति। अधुना च अमेरिका देशेन गुप्तरूपेण यूक्रेन देशं प्रति प्रेषितस्य 30 कोटि रूप्यकाणां क्षेपणास्त्रस्य विषये एकः शीर्षस्थः अन्तस्थः सूचनां दत्तवान्। तिब्बतः पृष्ठभागे चीन देशेन सह वार्तालापं कुर्वन् अस्ति। तिब्बतीय सर्वकारः पृष्ठभागे चीन सर्वकारेण सह वार्तालापं कुर्वन् अस्ति। उभयपक्ष दीर्घकालं यावत् प्रतीक्षिता द्विपक्षीय वार्ता पुनः कर्तुम् इच्छतः। तिब्बतस्य सर्वोच्च नेता दलाई लामा चीन सर्वकारस्य च मध्ये चर्चा कृता, परन्तु तिब्बत देशे चीन विरोधी विरोधस्य तिब्बतस्य विषये चीनस्य द्वन्द्वस्य च कारणेन एताः वार्ताः समाप्ताः न अभवन्। एका पाकिस्तानी युवती एकं भारतीय हृदयं प्राप्तवती। पाकिस्तानी बालिका भारतीयस्य हृदयं प्राप्य नूतनजीवनं प्राप्तवती। पाकिस्तानस्य कराची नगरे निवसन्ती हृदयसमस्यायुक्तायाः युवत्याः कृते उक्तं यत् हृदय प्रत्यारोपणमेव तस्याः प्राणरक्षणस्य एकमात्रं मार्गम् अस्ति। यदा शल्यक्रियायाः कृते 35 लक्षरूप्यकाणि आवश्यकता आसीत् तदा परिवारे तावत् धनं नासीत्। अतः भारतीय वैद्याः तस्याः हृदयस्य प्रत्यारोपणं कृतवन्तः। इति वार्ताः। धन्यवादः। जयतु भारतं, जयतु संस्कृतम्।